Stark. ஸ்ரீ குருபியோ நமஹ. பாணினீய சூத்ராணாம் அர்த்தாவகமார்த்தம் கேச்சன விஷயாக பூர்வம் விவேச்சனீயாக சந்தி. பாணினினா ஸ்வகீய சூத்ராணாம் அத்யந்த சங்க்ஷிப்தத்வஸ்ய சம்ரக்ஷணார்த்தம் சூத்ரார்த்தாவபோதனே காஷ்சன பரிபாஷாக அனுசிருதாஸ் சந்தி. உதாரணேன ஸ்பஷ்டீகரணம் கர்த்தும் சக்யதே. யதா அனுவிருத்தி இது ஏக பிரகார சூத்திரம் பிரத்யேகம் சூத்திரம் ஏகம் வாக்கியமேவ பவேத் பரந்து சூத்ரே கதாச்சித் ஏகமேவ பதம் ஸ்யாத் கதாச்சித் பதத்வயம் வா ஸ்யாத் தாவன் மாத்ரேண து வாக்கியம் பரிபூர்ணம் ந பவதி. தாதிஷ ஸ்தலே பாணி கிம் கரோதி தத் பூர்வ சூத்ரேப்யஹ பதானி அனுவர்த்தயதி. எவஞ்ச பூர்வேஷு சூத்ரேஷு வித்யமானானி பதானி சன்யோஜ்ய சூத்ரஸ்ய வாக்கியம் சம்பூர்ணம் கரணீயம் பவதி. ததா சம்பூர்ணஹ அர்த்தஹ லப்யதே. ஏவம் கரணார்த்தம் பாணினிஹி ஸ்வகீய சூத்ரேஷு கேஷுசித் பதேஷு ஸ்வரித ஸ்வரம் யோஜயதி. ஸ்வர விசேஷம் யோஜயதி ஸ்வரிதேன அதிகாரஹ. அஸ்மின் சூத்ரே ஸ்வரித ஸ்வரயுக்தம் யத் பதம் வர்த்ததே தத் பதம் அக்ரிம சூத்ரேஷ்வபி அனுவர்த்தனீயம். ப்ரதி சூத்ரம் தஸ்ய பதஸ்ய நிர்தேசேன சூத்ர பிரணயன அபேக்ஷயா ஏகஸ்மின் சூத்ரே படிதம் பதம் சர்வத்ர யோஜனீயம் இது உச்சதே சேத் தர்ஹி சூத்ர அக்ஷராணாம் லாகவம் ஸ்வரூபஸ்ய ஷரீர லாகவம் சித்யதி. ஏதாதிஷ அதிகாரஸ்ய சம்ரக்ஷணார்த்தம் க்ரமஹ அபி பாணினி சூத்ரேஷு அத்யந்தம் ஆவஶ்யகஹ. பாணினி சூத்ர பாணினா ஏன க்ரமேண சூத்ராணி பிரணீதானி சந்தி தத்ர சூத்ர க்ரமஸ்யாபி மகதி ஆவசியகதா வர்த்ததே. யதஹ அநேகானி பிரயோஜனானி பவந்தி. பஷ்யந்து ஏகம் சூத்திரம் பூர்வம் வர்த்ததே அபரம் சூத்திரம் பஷ்சாத் வர்த்ததே. விப்ரதிஷேதே பரம் காரியம் யத்ர விரோதஹ ஆயாதி தத்ர விப்ரதிஷேதே பரம் காரியம் இதி பரமேவ கர்த்தவியம் இதி ஞானார்த்தம் சூத்திர க்ரமஹ அபேக்ஷிதோ பவதி. பாணினினா ததா ததா சூத்ராணி பிரணீதானி தேன க்ரமேண பிரணீதானி யதா ஸ்வகீய பரிபாஷாஹ தத்ர சம்யக் உபயுக்தாஹ பவந்தி ததைவ சூத்ராணி பிரணீதானி. குத்ரசித் பஷ்யந்து அஷ்டௌ அத்யாயாஸ் சந்தி தேஷு அஷ்டமாத்யாயஸ்ய பிரதம பாத பர்யந்தம் சபாத சப்தாத்யாயி பவதி. ததப்பரம் அஷ்டமாத்யாயஸ்ய த்ரய பாதாஹ அவசிஷ்டாஸ் சந்தி சா த்ரிபாதி இதி விவஹ்ரியதே. இதானீம் சபாத சப்தாத்யாயி திருஷ்ட்யா த்ரிபாதி அசித்தா அசித்தத்வம் ஆரோப்யதே. ஏதத் திருஷ்ட்யா தன்னாஸ்தி. த்ரிபாத்யாமபி யானி சூத்ராணி சந்தி தத்ர பூர்வபூர்வ சூத்ர திருஷ்ட்யா உத்தரோத்தரம் சூத்திரம் அசித்தம் பவதி. ஏதத் சர்வம் பிரக்ரியாயாம் உபயுஜ்யதே.
एवं परिभाषाः कृताः पाणिन्या। तर्हि एतत् ज्ञानार्थं तु सूत्रक्रमज्ञानम् अत्यन्तम् आवश्यकम्। परन्तु अष्टाध्यायी क्रमेण थोड़ा ये करके कर दीजिए ना, हो गया। अष्टाध्यायी क्रमेण सूत्रार्थावबोधने तत्र श्रोतृणां क्लेशाधिक्यं रूपसिद्धि ज्ञाने अत्यंतं कष्टं स्यात् इति कृत्वा परवर्तिनः महानुभावाः तत्र क्रमं किञ्चित् परिवर्त्य अष्टाध्यायीक्रमस्य परिवर्तनं नास्ति, परन्तु बोधनक्रमं परिवर्त्य रूपसिद्ध्युपयोगितया नूतनक्रमेण सूत्रार्थं बोधितवन्तः इति स्थितिः अस्ति। एवञ्च सिद्धान्तकौमुदीक्रमेण, सिद्धान्तकौमुद्याः स्वकीयः कोऽपि क्रमः न, अयं क्रमस्तु ततः प्राचीनैरेव सम्पादितः, तेन क्रमेण गमने सूत्रक्रमः उपेक्षितो भवति इत्येतत् सर्वथा नमन्तव्यम्। सूत्रक्रमेण सूत्रं तु अस्माभिः कण्ठस्थीकर्तव्यमेव, तदा एव सूत्राणां पौर्वापर्यज्ञानं भवितुमर्हति। अतः अष्टाध्यायीक्रमस्तु अत्यन्तम् अनुपेक्षणीयः, ज्ञातव्यः एव, परन्तु सूत्र अर्थावबोधे परम् अन्यः क्रमः आश्रयणीयः इति वस्तुस्थितिः। एवं सति पाणिनीयसूत्राणाम् अर्थावबोधे अपेक्षिताः के के अंशाः इति किञ्चित् चिन्तयामः। इदानीं सूत्राणां विभागः षोडशः भवितुमर्हति, संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारः। विधिः इत्यत्रैव निषेधसूत्रमपि सङ्गृहीतं भवति, तदपि विधित्वेनैव सङ्गृहीतम्। अस्माभिः इदानीं क्रमेण सर्वेषां विवरणं न दीयते, यतः पाणिनिनापि तथा न कृतमस्ति। प्रायेण बहूनि संज्ञासूत्राणि प्रथमाध्यायस्य प्रथमपादे तेन स्थापितानि, परन्तु सर्वाणि संज्ञासूत्राणि एकत्र न तेन आनीतानि। एवं परिभाषासूत्राणि सर्वाण्यपि एकस्मिन् प्रकरणे इति तेन न कृतानि। एवञ्च संज्ञापरिभाषा एतद्द्वयं प्रायेण तत्र वर्तते इत्येव वक्तव्यम्, अन्यत्रापि परिभाषाः संज्ञाश्च सन्त्येव। अतः अष्टाध्यायीक्रमेण अस्माभिः संज्ञापरिज्ञानं परिभाषापरिज्ञानं सम्पाद्यते इत्यपि इदानीं दुष्करमेव, तथा उपयोगाय न भवति। अत्यन्तं प्रधानं सूत्रं किं भवति इत्युक्ते विधिसूत्रमेव। एवञ्च विधिसूत्रस्य सहकारिकारणानि सहकारीणि भवन्ति अन्यानि सर्वाण्यपि सूत्राणि, संज्ञासूत्रं, परिभाषासूत्रं, नियमसूत्रम्, एतत् सर्वमपि वस्तुतः विधिसूत्रं प्रधानं। संज्ञापरिभाषा एतद्वयमपि तत्र सहकारी, अधिकारसूत्रम् इत्यस्य कोऽपि अर्थः नास्ति, अतः तदीयं पदम् अन्यत्र अनुवर्तते तावदेव। तर्हि इदानीं विधिसूत्रे अस्माकं लक्ष्यं, विधिसूत्रमेव अस्माकं लक्ष्यं भवेत्। विधिसूत्रेण कः अर्थः बोध्यते, कथञ्च सः बोध्यते, तेन अस्माकं साधुस्वरूपज्ञानं भवितुमर्हति। इदमेव साधु, एतादृशः प्रयोगः साधुः इति निर्णयस्तु विधिसूत्राधीनः। विधिसूत्रस्य अर्थज्ञानार्थं संज्ञासूत्रं परिभाषासूत्रञ्च इति स्थितिः वर्तते। इदानीं सूत्रार्थपरिज्ञाने अस्माभिः कः क्रमः अवलम्बनीयः? मया इदं किमर्थम् उच्यते इत्युक्ते,
मया उदाहरणरूपेण कानिचित् सूत्राणि तथा निरूप्यन्ते, परन्तु अत्र उच्यमानः सर्वोऽपि अंशः स्वयमेव सूत्रान्तरेषु ज्ञातव्यः। मदीयवचनादेव सूत्रस्य अर्थपरिज्ञानं भवेत्, स्वयं सूत्रार्थं ज्ञातुं शक्तिः नास्ति इति दशा मा भूदित्येतदर्थं ये श्रोतारस्सन्ति तेषां सूत्रार्थपरिज्ञानरीतिः पूर्वम् उपपाद्यते चेत् अनेन क्रमेण ते स्वबुद्धिवशादेव सूत्रार्थम् अवगन्तुं प्रभवेयुः, शक्ताः भवेयुः। अतः इयं रीतिः प्रथमतः निरूप्यते। एकं सूत्रं गृहीतं चेत् तत्र प्रथमतः पदच्छेदः करणीयः भवति, कानि पदानि विद्यन्ते, एतत् परिज्ञानं तु पदच्छेदेनैव सम्भवति। पुनश्च यत् पदं वर्तते तत् कस्यां विभक्तौ वर्तते इत्यपि ज्ञातव्यं, का विभक्तिः अस्ति इति। एतत् ज्ञानं नास्ति चेत् तदा वाक्यार्थज्ञानं न भवितुमर्हति, एतत्तु सर्वत्र अपेक्ष्यते। पुनश्च सूत्रे यदि समस्तं पदम् आयाति, समासपदं, तर्हि तस्य विग्रहः अयमपि ज्ञातव्यः भवति, कथं कीदृशो विग्रहः विवक्षितः इति। ततः परं काश्चन परिभाषास्सन्ति, ताः परिभाषाः अत्र प्रवर्तन्ते वा न वा इति ज्ञातव्यं भवति। यथा सप्तम्यन्तं पदं वर्तते चेत् विधीयमानं कार्यं ततः पूर्वस्य भवति इति अस्ति परिभाषा। पञ्चम्यन्तं पदं वर्तते चेत् परस्य आदेशः, विधीयमानं कार्यं परस्य भवति इति अस्ति आदेशः परस्य, तस्मादित्युत्तरस्य, परस्य यद्विधीयते तद् आदौ भवति, पञ्चम्यन्तं चेत् परस्य कार्यं भवति इत्यादयः परिभाषाः भवन्ति। कुत्र तद्ग्रहणेन तदन्तग्रहणं भवति, निर्देशस्तु प्रत्ययस्य वर्तते, परन्तु अस्माभिः प्रत्ययान्तशब्दः तत्र स्वीकार्यो भवति। तर्हि एतादृशपरिभाषाः अवश्यं ज्ञातव्याः यस्मिन् सूत्रे एताः परिभाषाः प्रवर्तन्ते, तत्र अवश्यं याः परिभाषाः भवन्ति ताः अवश्यम् अवगन्तव्याः सन्ति। ततः परम् अनुवृत्तिः, अत्र योजनीयानि पदानि, कस्मात् सूत्रात् किं पदम् अनुवर्तते, अनुवृत्तस्य कदाचित् विपरिणामः अपि भवति, तदपि ज्ञातव्यमस्ति। अनुवृत्तिसमये कदाचित् क्रमेण अनुवृत्तिर्भवति, कदाचित् किञ्चित् व्यवहितस्यापि अनुवृत्तिर्भवति, कदाचित् शब्दमात्रम् अत्र अनुवर्तते, अर्थस्तु अन्यथा भवति, एवं बहुविधत्वं वर्तते। अतः अनुवृत्तं यत् पदं तत् कथं वाक्ये योजनीयम् इति अस्माभिर्ज्ञातव्यम्। इदानीं सर्वाणि पदानि यदा उपस्थितानि, ततः परं किं कस्य विशेषणम् इति अन्वयक्रमः अवश्यं ज्ञातव्यः, कुत्र अन्वेति इति। तदनन्तरम् उद्देश्यविधेयभावः ज्ञातव्यः वाक्यार्थे, अस्मिन् वाक्ये विधेयः अंशः कः तद् ज्ञातव्यं, किम् उद्देश्यं, किम् उद्दिश्य इदं विधीयत् इत्येवम् उद्देश्यविधेयभावपरिज्ञानम् अत्यन्तम् आवश्यकं। तदा एव सूत्रार्थः विशदतया अवगतो भवति, अन्यथा न ज्ञातुं शक्यते। एतत् सर्वं ज्ञातं चेत् अस्माभिः अग्रे गन्तुं शक्यते। अनेन सूत्रेण इदं कार्यं क्रियते, लक्ष्यं प्रदर्श्य तत्र लक्ष्ये इदं लक्षणं योजनीयं भवति। अयं क्रमः सार्वत्रिकः, सर्वेषु सूत्रेषु अर्थावगमस्य अयं प्रकारः इति ज्ञातव्यम्। उदाहरणरूपेण किञ्चित् पश्यामः वा। यद्यपि अस्माकं क्रमः सन्धिविषये भविष्यति अग्रे, सन्धिप्रकरणम् अष्टाध्याय्यां षष्ठाध्याये भवति, षष्ठाध्याये
सैव विषयः सुलभः इति कृत्वा पूर्वं निरूपणीयः भवेत्। सुगमः तावन्मात्रं न बाहुल्येन उपयुज्यते, तस्मात् सन्धिविषयः अस्माभिः प्रथमं निरूप्यते। परन्तु इदानीं सूत्रस्य अर्थावबोधार्थं किं किं करणीयम् इति उक्तं किल, एतत् निरूपणार्थम् एकम् उदाहरणं प्रदर्श्यते। पश्यन्तु, इको यणचि इति एकं सूत्रमस्ति। अस्माभिः किं करणीयम्? इको यणचि इति सूत्रे कति पदानि सन्ति, पदच्छेदः प्रथमं करणीयः। इकः, यण्, अचि, पदत्रयम्, पदच्छेदो जातः। इतः परम् इकः इति का विभक्तिः इति ज्ञातव्यम्। इकः इति अत्र इक् इति संज्ञा वर्तते, एतदर्थं संज्ञासूत्रं ज्ञातव्यं। प्रत्याहारः, प्रत्याहारविषये तु मया एकस्मिन् दिवसे उक्तमस्ति। अतः इक् इति प्रत्याहारः इति प्रथमतः अर्थः ज्ञातव्यः अस्ति। इकः इति का विभक्तिः? इक् इकौ इकः प्रथमा बहुवचनमपि भवितुमर्हति, पञ्चमी बहुवचनं, पञ्चमी एकवचनं भवितुमर्हति, षष्ठी एकवचनं भवितुमर्हति। अतः का विभक्तिः? षष्ठी इति निर्णयेन ज्ञातव्यम्। यण् इति प्रत्याहारः, यण् इति प्रथमान्तम् इति ज्ञातव्यं, प्रथमैकवचनम्। एवम् अचि इति वर्तते, अचि इति अच् शब्दस्य सप्तम्येकवचनं, त्रीण्येव पदानि सन्ति, इकः यण् अच्, इकः यण् अच्। न वाक्यं पूर्णम्, इतोपि किञ्चित् अपेक्षते। समासस्तु अत्र नास्ति, अत्र सर्वं विषकलितमेव पदं वर्तते। परिभाषाः अत्र प्रवर्तितुं शक्नुवन्ति। अत्र इकः इति षष्ठी वर्तते, इकः इत्यस्य कुत्र अन्वयः? इकः अत्र सामान्यतः सम्बन्धसामान्ये या षष्ठी भवति तत्र अवयवावयविभावः भवति चेत् षष्ठी भवति, एवं सम्बन्धविशेषः निर्धार्यते। रामस्य पिता, रामस्य इति षष्ठी वर्तते खलु, अनया षष्ठ्या सम्बन्धः बोध्यते। कस्सम्बन्धः इति वयं जानीमः, पितापुत्रभावः, ज्ञायते खलु, एवमेव इति। एवं मम हस्तः, मम षष्ठ्यन्तं वर्तते, हस्तः इत्यनेन सम्बन्धः ज्ञायते। मम हस्तस्य च कः सम्बन्धः षष्ठ्या बोध्यते? मम इति शरीरं स्वीक्रियताम्, अवयवावयविभावः। मम इति अहम् इदं शरीरं स्वीकृत्य वदामि लोकव्यवहारे, तर्हि अस्य शरीरस्य हस्तः अवयवः भवति। एवं तत्र तत्र षष्ठ्यर्थसम्बन्धः कः इति अस्माभिः ज्ञायते। परन्तु यत्र एवं सम्बन्धविशेषो न ज्ञायते, तस्मिन् स्थले यदि षष्ठ्यन्तं वर्तते सूत्रे, तदा तत्र स्थाने इति शब्दः योजनीयः इति, षष्ठीस्थाने योगः इति परिभाषा वर्तते। षष्ठी स्थाने योगः, यत्र सम्बन्धविशेषः षष्ठ्यर्थः न निर्धारितः, तत्र स्थाने इति एकं पदं योजनीयम्। तर्हि इकः इति षष्ठी वर्तते, तस्य केन कः सम्बन्धः इति न ज्ञायते, न निर्धारितं। तर्हि अस्यां दशायां षष्ठीस्थाने योगः इति सूत्रं प्रवर्तते, तर्हि इकः स्थाने इदं लब्धं, यण् भवति। इकः स्थाने यण् भवति, अत्र एकस्य स्थाने किञ्चित् अन्यद् विधीयते चेत् विधेयस्य आदेशः इति नाम, यस्य स्थाने इति उच्यते तस्य स्थानि इति नाम। आदेशः यदा भवति तदा तत्र स्थानि अपगच्छति। एकः पूर्वं यः भवति वर्णः, तस्य स्थाने आदेशः इति
आयाति इति यदा उच्यते तदा पूर्वं स्थितो वर्णः अपगच्छति अन्यः वर्णः तत्र आगच्छति स्थाने इति शब्दस्य अयं महिमा एवञ्च तदुपरि न आगच्छति सः अपगच्छति अयम् आगच्छति शत्रुवद् आदेशः इति कथयन्ति यः राजा पूर्वं वर्तते यदि शत्रुः आक्रमणं कृत्वा जयं प्राप्नोति तदा तं राजानं ततः निष्कास्य स्वयं तस्मिन् स्थाने राजा सोऽपि भवतु अहमपि भवामि इति न वदति एवञ्च शत्रुवद् आदेशः यस्य स्थाने आदेशः सः न भवति अनन्तरम् आदेश एव भवति समीचीनं स्थाने इति उच्यते चेत् आदेशः इति ज्ञातुं शक्यते विधेयः आदेशः इति इदं जातम् अनन्तरं पश्यन्तु अचि इति सप्तम्यन्तं पदं वर्तते यदा सप्तम्यन्तं पदं भवति तदा एका परिभाषा वर्तते तस्मिन् इति निर्दिष्टे पूर्वस्य सप्तम्यन्तपदेन यः वर्णः निर्दिष्टः भवति तस्मात् अव्यवहितपूर्वस्य सः आदेशो भवति इति ज्ञातव्यम् इकः स्थाने यण् भवति अनेन सूत्रेण यण् विधीयते यण् आदेशो विधीयते कस्य स्थाने इकः स्थाने परन्तु अचि सति इति वर्तते खलु अचि सति इत्युक्ते अचि पूर्वस्मिन् सति वा परस्मिन् सति वा इदानीं परिभाषासूत्रम् आगच्छति अचि इति सप्तम्यन्ततया निर्देशो वर्तते तस्मात् अयं यण् आदेशः अचः पूर्वं यः इक् वर्तते तस्य स्थाने एव तस्मिन्निति निर्दिष्टे पूर्वस्य एतावता किं जातम् अचि सति ततः पूर्वस्य इकः स्थाने यण् आदेशः स्यात् इति जातं स्यात् इति तु योजनीयं संहितायाम् इति अधिकारसूत्रम् अत्र वर्तते संहिता इत्यपि पारिभाषिकशब्दः परस्सन्निकर्षसंहिता इत्यनेन उच्यते तत्र द्वयोः वर्णयोर्वा वर्णयोः इत्येव इदानीं भवतु अवर्जनीयः यः कालः व्यवधायकत्वेन आगच्छति तदधिककालव्यवधानाभावः किञ्चित् कालव्यवधानं तु उच्चारणावसरे सह्यं पूर्ववर्णस्य उत्तरवर्णस्य च मध्ये कश्चन अणुमात्रः वा कश्चन कालः अवश्यं भवति तदपेक्षया अधिककालव्यवधान अभावः संहिता इति उच्यते परस्सन्निकर्षसंहिता यदा संहिता भवति तदा एव अयं विधिः प्रवर्तते संहितायां तर्हि किं जातं संहिता सर्वत्र भवति इति वक्तुं न शक्यते संहिता कुत्र नित्या कुत्र अनित्या कुत्र इति एतत् परिज्ञानार्थं तु एकः श्लोकः वर्तते संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे स्थलत्रयं तत्र संहिता नित्या वाक्ये तु सा विवक्षाम् अपेक्षते एतद् भिन्नस्थले संहिता अनित्या भवताम् इच्छा अस्ति चेत् कर्तुं शक्यते नास्ति चेत् न एवञ्च संहिता यदा विवक्षिता भवति तदा अयमादेशः प्रवर्तते अन्यथा एवञ्च सूत्रार्थः कः सम्पन्नः अचः अव्यवहितपूर्वः यः इक् तस्य स्थाने यण् आदेशः भवति संहिताविषये
संहितायां विषये इति सूत्रार्थसम्पन्नः तत्र अजव्यवहितपूर्व इति कथनं तु किञ्चित् क्लिष्टम् इति कृत्वा सामान्यभाषया एवं वर्ण्यते इकः स्थाने यणादेशः स्यात् अचि परे अचः पूर्वस्य इति वक्तव्ये अचि परे इति कथनं समानार्थकं भवति अतः तेन सुलभतया बोधो भवति परन्तु इदानीं विधेयं किम् उद्देश्यं किम् इति यदि विभागः क्रियते तर्हि यण् आदेशः अत्र विधेयः यणादेशविधायकम् इदं सूत्रम् कस्य स्थाने विधत्ते अचः पूर्वः यः इक् वर्तते तस्य स्थाने तदुद्देश्यम् एवं विभज्य ज्ञातव्यम् उदाहरणं पश्यन्तु दधि आनय दधि आनय भोजनार्थं दधि इति एकं पदं वर्तते आनय इति अपरं पदं वर्तते इदानीं इको इणचि इति सूत्रस्य प्रवृत्तिः तत्र वर्तते वा न वा इति इदं लक्ष्यम् अस्मिन् लक्ष्ये इदं सूत्रं प्रवर्तते न वा इति अस्माभिः एतद् अर्थम् अवगत्य अनन्तरं चिन्तनीयम् यण् आदेशः कस्य स्थाने विधीयते यः इक् इक् प्रत्याहारस्थवर्णः अच् प्रत्याहारस्थवर्णात् अव्यवहितपूर्वो भवति दधि आनय इत्यत्र यदा मम संहिता विवक्षा भवति यद्यपि अत्र संहिता स्वेच्छया कर्तुं शक्यते अकर्तुमपि शक्यते यदा विवक्षा भवति तदा दध्यानय इति प्रयोगः इष्टः तादृशप्रयोगसिद्धिश्च अनेन सूत्रेण भवति कथं दधि इति इकारान्ततया एकं पदं वर्तते आनय इति आकारादि अपरं पदं वर्तते अत्र आकारः अच् भवति तस्य अव्यवहितपूर्वः इक् भवति दधि इति इकारः तर्हि अचि परे पूर्वं स्थितः इक् अयं भवति एतादृशः यः इक् तस्य स्थाने यण् आदेशः विधीयते तर्हि इकारस्य स्थाने यकारादेशो जातः यकारादेशः इकारस्य स्थाने तत्रापि पुनः परिभाषा अपेक्ष्यते इकारस्य स्थाने यकार एव इति कथं निर्णयः अत्र विद्यते इकारः परन्तु यण् आदेशः यदा उच्यते तदा यण् शब्देन य व र ल इति चत्वारः वर्णाः उपस्थिताः भवन्ति तेषां मध्ये यकार एव इति कथम् इत्यत्र तु पुनः परिभाषान्तरम् अपेक्षते भवतु सामान्यतः उदाहरणे सूत्रं कथं योजनीयम् इत्येतत् ज्ञानार्थम् इदानीं प्रदर्शनरूपेण मया उक्तं तर्हि इकारस्य स्थाने यकारादेशो भवति दध्य आनय दध्यानय रूपं सिद्धं सूत्रार्थः यदि सम्यक् ज्ञायते तदा लक्ष्ये तस्य योजनं लक्षणस्य योजनम् अस्माभिः कर्तुं शक्यते लक्ष्ये यदा लक्षणस्य योजनं क्रियते तदा अन्योपि एकः विषयः अवश्यं परिशीलनीयः सूत्रे लक्ष्यस्य अथवा उद्देश्यस्य परिचयार्थं ये शब्दाः प्रयुक्ताः सन्ति तेषां प्रयोजनमपि अस्माभिश्चिन्तनीयं यथा अचि इति वर्तते अचि ततः अचि स्थिते ततः प्राक् नाम अव्यवहितपूर्वं यः इक् वर्तते सः इक् इक् इत्युक्ते यः कोऽपि इक् सर्वोऽपि इक् आयाति परन्तु अचि इक् इति उच्यते चेत् अचः अव्यवहितपूर्वः इक् स एव आयाति पश्यन्तु अन्यत् किमपि उदाहरणं वदन्तु इति अत्र इति अत्र इति अत्र इति इत्यत्र प्रारम्भे एव इकारः एकः वर्तते
अयम् इक् भवति अत्र इति पुनः अच् वर्तते इति इति तकारोत्तरमपि अज् वर्तते ततः प्राक् अयम् इकारः वर्तते इक् तत्र किमर्थम् अयं यणादेशो न भवति इति इत्यत्र तकारात् पूर्वः एकः इकारः तकारात् पश्चात् एकः इकारः वर्तते तत्र पूर्वः यः आदिमः इकारः तस्य स्थाने अयं यणादेशः कुतो न भवति कुतो न भवति इत्यस्य प्रश्नस्य उत्तरम् अत्र वर्तते यस्मात् कारणात् ततः अव्यवहितपरः अच् नास्ति इति शब्दे प्रथमः इकारः गृह्यते चेत् तदनन्तरः वर्णः कः तकारः तकारः न अच् तकारः हल् भवति तर्हि अयम् इकारः अच् पूर्वः अजव्यवहितपूर्वः न सञ्जातः अचि परे यः इकारः तस्य स्थाने एव खलु यण् विधीयते अयम् अचि परे भवन् इकारः न भवति अजव्यवहितपूर्वः अयं न भवति तस्मात् तस्य स्थाने नास्ति एवमेव वैपरीत्येनापि चिन्तयितुं शक्यते इति तकारोत्तरं यः इकारः वर्तते दधि दधि इत्यत्र धकारोत्तरं यः इकारः वर्तते तस्य पूर्वम् अच् वर्तते अकारः पूर्वं द इति दकारोत्तर अकारः अस्ति तम् अचम् आदाय परस्य दधि इति इकारस्य कुतः यणादेशो नास्ति अचि सति इकः यणादेशः कुतो नास्ति यतः मध्ये व्यवधानमस्ति मध्ये व्यवधानमस्ति इत्येव न ततः पूर्वः अयं न भवति ततः परः अयं भवति व्यवधानं नास्ति चेदपि परस्य अयमादेशो न पूर्वस्यैव यथा दधि उत्तमं वर्तते दधि उत्तमम् इति वदामः दधि इति पूर्वः वर्णः अपि इकारः इक् भवति पश्चात् उकारः यः वर्णः वर्तते सोपि इक् भवति पूर्वो वर्णः अपि अच् भवति उत्तरः वर्णः अपि अच् भवति इदानीं पूर्वम् इकारः वर्तते तम् आदाय उत्तरस्य उकारस्य यणादेशः कुतो न एतदर्थम् अजव्यवहितपूर्वस्य इति कथनम् आवश्यकम् पूर्वः यः इकारः सः अज् अव्यवहितपूर्वः भवति उत्तरः उकारः इक् भवति परन्तु अज् अव्यवहितपूर्वो न अजव्यवहितोत्तरः भवति सः एवञ्च सूत्रार्थ अवगमवेलायां सम्यक् तत् लक्ष्यं यस्य स्थाने विधीयते तत् अस्माभिर्ज्ञातव्यम् अज् अव्यवहितपूर्वस्य इकारस्य इकः यण् आदेशः तर्हि अत्र सर्वं यत्र यत्र दोषः आयाति सर्वोऽपि दोषः वारितो भवति एवं रीत्या एकं विधिसूत्रं गृहीतं चेत् तत्र विधिसूत्रस्य सम्यक् अर्थः अनेन क्रमेण अवगन्तव्यः अवगन्तुं स्वयमेव प्रयत्नः करणीयः तत्कृते पुस्तकानि बहूनि सन्ति तादृशपुस्तकसाहाय्येन स्वयम् अवगन्तुं शक्यते एता अनेन सूत्रेण उक्तः यः अर्थः सः मनसि अस्माभिः सर्वदा स्मरणीयः तर्हि बहुत्र उपयोगः भविष्यति एवञ्च सूत्रार्थावगम उपोद्घातरूपेण इदानीं मया किञ्चित् उक्तम् उक्त्वा इदानीं समापयामि इदानीं गीतादेव्याः प्रश्नः अस्ति स्वरनिर्णयः कीदृशं भवति अधुना स्वरसहितपाठम् अस्ति वा इति एतद्विषये अपि वक्तव्यमस्ति पाणिनिना यस्मिन् पदे स्वरितः स्थापितः सः इदानीं केवलं सम्प्रदायेनैव अवगन्तुं शक्यते पाठः नास्ति तथा चिह्नमपि किमपि नास्ति
अष्टाध्यायी पुस्तकं दृष्ट्वा अथवा ये पठन्ति तत् श्रुत्वा वा अस्मिन् पदे स्वरितः वर्तते इति न ज्ञातुं शक्यते। एवञ्च पाणिनिशिष्यपरम्परया अस्मिन् सूत्रे इदं पदं स्वरितयुक्तम् अस्ति इत्येतत् ज्ञातव्यम्। आप्तवाक्यं प्रमाणम्। एवञ्च तद्विश्वासः कथमिदम् इति न प्रष्टुं शक्यते। अवगम्यते? अयमेव तदवगमे उपायः, अन्यः उपायः नास्ति।